श्री श्यामलादण्डकं कालिदास विरचितम्। माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुळवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः। माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलाशुकप्रिये जय जननी सुधा समुद्रान्तरुद्यन्मणिद्वीपसंरूढ बिल्वाटवीमध्यकल्पद्रुमा कल्पकादम्ब कान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्ध सङ्गीत सम्भावना सम्भ्रमालोल नीपस्रगाबद्ध चूलीसनातत्रिके सानुमत्पुत्रिके शेखरीभूतशीतांशुरेकामयूकावलीबद्ध सुस्निग्ध नीलालकश्रेणि शृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सन्निबभ्रूलता पुष्पसन्दोह सन्देह कृल्लोचने वाक्सुदासेचने चारुगोरोचना पङ्ककेलीललामाभिरामे सुरामे रमे प्रोल्लसद्वालिका मौक्तिकश्रेणिका चन्द्रिका मण्डलोद्भासि लावण्यगण्डस्थलन्यस्त कस्तूरिका पत्ररेखा समुद्भूत सौरभ्य सम्भ्रान्त भृङ्गाङ्गना गीत सान्द्रीभवन्मन्द्रतन्त्रीस्वरे सुस्वरे भास्वरे वल्लकी वादन प्रक्रियालोलतालीदलाबद्ध ताटङ्कभूषा विशेषान्विते सिद्धसम्मानिते दिव्यहालामदोद्वेलखेलालसच्चक्षुरान्दोलन श्रीसमाक्षिप्तकर्णैकनीलोत्पले निर्मले पूरिताशेषलोकाभिवाञ्छाफले श्रीफले स्वेदबिन्दुलसत्पाललावण्य निष्यन्द सन्दोह सन्देह कृण्णासिकामौक्तिके सर्वमन्त्रात्मिके सर्वसिद्ध्यात्मिके कालिके मुग्धमन्दस्मितोदार वक्त्रस्फुरत्पूगकर्पूरताम्बूलकण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावली निर्मलालोलकल्लोल सम्मेलनस्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे सुललितनवयौवनारम्भ चन्द्रोदयोद्वेल लावण्य दुग्धार्णवाविर्भवत्कम्बुबिम्बोकभृत्कन्तरे सत्कलामन्दिरे मन्तरे दिव्यरत्नप्रभाबन्धुरच्चन्न हारादिभूषा समुद्योतमानानवद्याङ्गशोभे शुभे रत्नकेयूररश्मिच्छटापल्लवप्रोल्लसद्दोर्लताराजिते योगिभिः पूजिते विश्वदिङ्मण्डलव्याप्तमाणिक्यतेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधुभिः सत्कृते वासरारम्भवेला समुज्जृम्भमानारविन्दप्रतिद्वन्द्विपाणिद्वये सन्ततोद्यद्वये अद्वये दिव्यरत्नोर्मिकादीदितिस्तोम सन्ध्यायमाणाङ्गुलीपल्लवोद्यन्न केन्दुप्रभामण्डले सन्नताकण्डले चित्प्रभामण्डले प्रोल्लसत्कुण्डले तारकाराजिनीकाशहारावलिस्मेरचारुस्तनाभोगभाराणमन्मध्यवल्लीवलिच्छेद वीची समुल्लास सन्दर्शिताकार सौन्दर्यरत्नाकरे वल्लकी भृत्करे किङ्करश्रीकरे हेमकुम्भोपमोत्तुङ्गवक्षोजभारावनम्रे त्रिलोकावनम्रे लसद्वृत्तगम्भीरनाभिसरस्तीरशैवालशङ्काकरश्यामरोमावलीभूषणे। मञ्जुसम्भाषणे चारुषिञ्चत्कटीसूत्रनिर्भर्त्सितानङ्गलीलाधनुषिञ्चिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेखलाभास्वरश्रोणिशोभाजितस्वर्णभूभृत्तले चन्द्रिकाशीतले विकसितनवकिंशुकातम्रदिव्यांशुकच्छन्न चारूरुशोभापराभूतसिन्दूर शोणायमानेन्द्रमातङ्गहस्तार्गले वैभवानर्गले श्यामले कोमलस्निग्धनीलोत्पलोत्पादितानङ्गतूणीरशङ्काकरोदारजङ्गालते चारुलीलागते नम्रदिक्पालसीमन्तिनी कुन्तलस्निग्धनीलप्रभापुञ्च सञ्जात दूर्वाङ्कुराशङ्कसारङ्गसंयोग रिङ्कण्णकेन्दुज्ज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वाणीश कीनाश दैत्येश यक्षेश वाय्वग्निकोटीरमाणिक्य सङ्गृष्ट पालातपोद्दाम लाक्षारसारुण्य तारुण्य लक्ष्मीगृहीताङ्घ्रिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेश दुर्गावटुक्षेत्रपालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्चुलामेन काद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः शक्तिभिः सेविते धात्रिलक्ष्म्यादिशक्त्यष्टकैः संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते भैरवी संवृते पञ्चबाणात्मिके पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्तेन चानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे छन्दसामोजसा भ्राजसे गीतविद्याविनोदातितृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्चेतसा वेदसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरैर्गीयसे श्रवणहरण दक्षिण क्वाणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्च्यसे सर्वसौभाग्यवाञ्छावतीभिर्वधूभिः सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाटुगाथा समुच्चारणं कण्ठमूलोल्लसद्वर्णराजित्रयं कोमलश्यामलोदारपक्षद्वयं तुण्डशोभातिदूरीभवत् शुकन्तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेनाक्षमालामपि स्फाटिकीं ज्ञानसारात्मकं पुस्तकं चाङ्कुशं पाशमाबिभ्रतीयेन सञ्चिन्त्यसे तस्य वक्तान्तरात् गद्यपद्यात्मिका भारती निःसरेत् येन वायावका भाकृतिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पुरुषा येन वाशातकुम्भद्युतिर्भाव्यसे सोऽपि लक्ष्मीसहस्रैः परिक्रीडते किन्न सिद्ध्येद्वपुष्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायतः तस्य लीला सरोवारिदेः तस्य केलीवनं नन्दनं तस्य भद्रासनं भूतलं तस्य वाग्देवता किङ्करी तस्य चाज्ञाकरी श्रीस्वयम् सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वतन्त्रात्मिके सर्वशक्त्यात्मिके सर्वपीठात्मिके सर्ववेदात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्ववर्णात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वदीक्षात्मिके सर्वमुद्रात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे हे जगन्मातृके पाहि मां पाहि मां पाहि मां देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः। इति श्यामलादण्डकं सम्पूर्णम्। श्यामला नवरत्नमालिका स्तोत्रं कालिदास विरचितम्। ओङ्कारपञ्जरशुकीम् उपनिषद् उद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्याम् अमन्तर्विभावये गौरीम्। ओङ्कारपञ्जरशुकीम् उपनिषद् उद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्याममन्तर्विभावये गौरीम्। दयमानदीर्घनयनां देशिकरूपेण दर्शिताभ्युदयां वामकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे श्यामतनुसौकुमार्यां सौन्दर्यानन्दसम्पदुन्मेषां तरुणिमकरुणापूरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरितवीणा नादरसास्वादनवनवोल्लासं मुखमम्ब मोदयतु मां मुक्ता ताटङ्कमुग्धहसितन्ते सरिगमपदनिरतान्तां वीणा सङ्क्रान्तकान्तहस्तान्तां शान्तां मृदुलस्वान्तां कुचभरतान्तां नमामि शिवकान्ताम्। अवटुतटघटितचूली ताडिततालीपलाशताटङ्कां वीणावादनवेला कम्पितशिरसां नमामि मातङ्गीम्। वीणारवानुषङ्गं विकचमुकाम्बोजमाधुरीभृङ्गं करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गं मणिभङ्गमे च काङ्गीं मातङ्गीं नौमि सिद्धमातङ्गीं यौवनवनसारङ्गीं सङ्गीताम्बोरुहानुभवभृङ्गीं। मेचकमासे चणकं मिथ्यादृष्टान्तमध्यभागन्ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये। नवरत्नमाल्यमेतद् रचितं मातङ्गकन्यकाभरणं यः पठति भक्तियुक्तः स भवेद् वागीश्वरः साक्षात्। नवरत्नमाल्यमेतद् रचितं मातङ्गकन्यकाभरणं यः पठति भक्तियुक्तः स भवेद् वागीश्वरः साक्षात्। इति कालिदास विरचित श्री श्यामला नवरत्नमालिका स्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः।